अथैकत्रिंशः सर्गः। ततस्तमक्षोभ्यबलम् लङ्कायाम् नृपतेश्चराः सुवेले राघवम् शैले निविष्टम् प्रत्यवेदयन्। चाराणाम् रावणः श्रुत्वा प्राप्तम् रामम् महाबलम् जातोद्वेगोऽभवत् किञ्चित् सचिवानिदमब्रवीत्। मन्त्रिणः शीघ्रमायान्तु सर्वे वै सुसमाहिताः अयम् नो मन्त्रकालो हि सम्प्राप्त इति राक्षसाः। तस्य तच्छासनम् श्रुत्वा मन्त्रिणोऽभ्यागमन् द्रुतम्। ततः समन्त्रयामास राक्षसैः सचिवैः सह मन्त्रयित्वा तु दुर्धर्षः क्षमम् यत्तदनन्तरम् विसर्जयित्वा सचिवान् प्रविवेश स्वमालयम्। ततो राक्षसमादाय विद्युज्जिह्वम् महाबलम् मायाविनम् महामायम् प्राविशद्यत्र मैथिली। विद्युज्जिह्वम् च मायाज्ञमब्रवीद्राक्षसाधिपः मोहयिष्यावहे सीताम् मायया जनकात्मजाम्। शिरो मायामयम् गृह्य राघवस्य निशाचर माम् त्वम् समुपतिष्ठस्व महच्च सशरम् धनुः। एवमुक्तस्तथेत्याह विद्युज्जिह्वो निशाचरः दर्शयामास ताम् मायाम् सुप्रयुक्ताम् स रावणे। तस्य तुष्टोऽभवद्राजा प्रददौ च विभूषणम् अशोकवनिकायाम् च सीता दर्शनलालसः। नैरृतानामधिपतिः संविवेश महाबलः ततो दीनामदैन्यार्हाम् ददर्श धनदानुजः। अधोमुखीम् शोकपरामुपविष्टाम् महीतले भर्तारम् समनुध्यान्तीमशोकवनिकाम् गताम्। उपास्यमानाम् घोराभिराक्षसीभिरदूरतः उपसृत्य ततः सीताम् प्रहर्षम् नाम कीर्तयन्। इदम् च वचनम् धृष्टमुवाच जनकात्मजाम् सान्त्व्यमाना मया भद्रे यमाश्रित्य विमन्यसे। खरहन्ता स ते भर्ता राघवः समरे हतः छिन्नम् ते सर्वथा मूलम् दर्पश्च निहतो मया। व्यसनेनात्मनः सीते मम भार्या भविष्यसि विसृजैताम् मतिम् मूढे किम् मृतेन करिष्यसि। भवस्व भद्रे भार्याणाम् सर्वासामीश्वरी मम अल्पपुण्ये निवृत्तार्थे मूढे पण्डितमानिनि। शृणु भर्तृवधम् सीते घोरम् वृत्रवधम् यथा समायातः समुद्रान्तम् हन्तुम् माम् किल राघवः। वानरेन्द्रप्रणीतेन बलेन महता वृतः सन्निविष्टः समुद्रस्य पीड्यतीरमथोत्तरम्। बलेन महता रामो व्रजत्यस्तम् दिवाकरे अथाध्वनिपरिश्रान्तमर्धरात्रे स्थितम् बलम्। सुखसुप्तम् समासाद्य चरितम् प्रथमम् चरैः तत्प्रहस्तप्रणीतेन बलेन महता मम। बलमस्य हतम् रात्रौ यत्र रामः स लक्ष्मणः पट्टिशान् परिघांश्चक्रान् वृष्टीन् दण्डान् महायुधान् बाणजालानि शूलानि भास्वरान् कूटमुद्गरान् यष्टीश्च तोमरान् प्रासांश्चक्राणि मुसलानि च उद्यम्योद्यम्य रक्षोभिर्वानरेषु निपातिताः। अथ सुप्तस्य रामस्य प्रहस्तेन प्रमाथिना असक्तम् कृतहस्तेन शिरश्छिन्नम् महासिना। विभीषणः समुत्पत्य निगृहीतो यदृच्छया दिशः प्रव्राजितः सैन्यैर्लक्ष्मणः प्लवगैः सह। सुग्रीवो ग्रीवया सीते भग्नया प्लवगाधिपः निरस्तहनुकः सीते हनूमान् राक्षसैर्हतः। जाम्बवानथ जानुभ्यामुत्पतन्निहतो युधि पट्टिशैर्बहुभिश्चिन्नो निकृत्तः पादपो यथा। मैन्दश्च द्विविदश्चोभौ तौ वानरवरर्षभौ निःश्वसन्तौ रुदन्तौ च रुधिरेण परिप्लुतौ। असिनाव्यायतौ छिन्नौ मध्ये ह्यरिनिषूदनौ अनुश्वसिति मेदिन्याम् पनसः पनसो यथा। नाराचैर्बहुभिश्चिन्नः शेते दर्याम् दरीमुखः कुमुदस्तु महातेजा निष्कूजन् सायकैर्हतः। अङ्गदो बहुभिश्चिन्नः शरैरासाद्य राक्षसैः
परितो रुधिरोद्गारीक्षितौ निपतितोऽङ्गदः हरयो मथिता नागैरथजालैस्तथा परे शयानामृदितास्तत्र वायुवेगैरिवाम्बुदाः प्रसृताश्च परे त्रस्ता हन्यमाना जघन्यतः अनुद्रुतास्तु रक्षोभिः सिंहैरिव महाद्विपाः सागरे पतिताः केचित् गगनमाश्रिताः वृक्षानुपारूढा वानरीम् वृत्तिमाश्रिताः सागरस्य च तीरेषु शैलेषु च वनेषु च पिङ्गलास्ते विरूपाक्षैराक्षसैर्बहवो हताः एवम् तव हतो भर्ता ससैन्यो मम सेनया क्षतजार्द्रम् रजोध्वस्तमिदम् चास्याहृतम् शिरः ततः परमदुर्धर्षो रावणो राक्षसेश्वरः सीतायामुपशृण्वत्याम् राक्षसीमिदमब्रवीत् राक्षसम् क्रूरकर्माणम् विद्युज्जिह्वम् समानय येन तद्राघवशिरः सङ्ग्रामात् स्वयमाहृतम् विद्युज्जिह्वस्तदा गृह्य शिरस्तत्सशरासनम् प्रणामम् शिरसा कृत्वा रावणस्याग्रतस्थितः तमब्रवीत् ततो राजा रावणो राक्षसम् स्थितम् विद्युज्जिह्वम् महाजिह्वम् समीपपरिवर्तिनम् अग्रतः कुरु सीतायाः शीघ्रम् दाशरथेः शिरः अवस्थाम् पश्चिमाम् भर्तुः कृपणा साधु पश्यतु एवमुक्तम् तु तद्रक्षः शिरस्तत्प्रियदर्शनम् उपनिक्षिप्य सीतायाः क्षिप्रमन्तरधीयत रावणश्चापि चिक्षेप भास्वरम् कार्मुकम् महत् त्रिषु लोकेषु विख्यातम् रामस्यैतदिति ब्रुवन् इदम् तत्तव रामस्य कार्मुकम् ज्यासमावृतम् इह प्रहस्तेनानीतम् तम् हत्वा निशिमानुषम् स विद्युज्जिह्वेन सहैव तच्छिरोधनुश्च भूमौ विनिकीर्यमाणः विदेहराजस्य सुताम् यशस्विनीम् ततोऽब्रवीत्ताम् भवमेव शानुगा। इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये युद्धकाण्डे 31 सर्गः।